ब्रह्मलोके च ये सर्पाः शेषनागपुरोगमाः नमोस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। विष्णुलोके च ये सर्पाः वासुकि प्रमुखाश्च ये नमोस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रुद्रलोके च ये सर्पास्तक्षक प्रमुखास्तथा नमोस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। खांडवस्य तथा दाहे स्वर्गं ये च समाश्रिताः नमोस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। सर्पसत्रे च ये सर्पाः आस्तिकेन च रक्षिताः नमोस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। मलये चैव ये सर्पाः कार्कोटक प्रमुखाश्च ये नमोस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः नमोस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। समुद्रे चैव ये सर्पाः पाताले चैव संस्थिताः नमोस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ये सर्पाः पर्वताग्रेषु दरीसन्धिषु संस्थिताः नमोस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ग्रामे वा यदि वारण्ये ये सर्पाः प्रचरन्ति हि नमोस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। पृथिव्यां चैव ये सर्पाः पिलसंस्थिताः नमोस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रसातले च ये सर्पाः अनन्ताद्याः महाविशाः नमोस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। इति सर्पस्तोत्रम्।